एवं वेद रोचनो रोचमानशोभनशोभमानः धान्यं धनं पशुं बहुपुत्र लाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। यजमान्याः यजमानस्य दम्पत्योः बाला चामुण्डेश्वरी समेत अमरेश्वरस्वामिनग्रह प्रदात् सिद्ध्यर्थेन श्रीमन्तो महान्तो न गृह्णन्तु। अनेन यजमान्याः यजमानस्य दम्पत्योः अलवेल्मुखपद्मावती समेत वेङ्कटेश्वरस्वामिनग्रह कृपाकटाक्ष सिद्ध्यर्थेन श्रीमन्तो महान्तो न गृह्णन्तु। यजमान्याः यजमानस्य दम्पत्योः राज्यलक्ष्मी समेत लक्ष्मीनरसिंहस्वामिनग्रह कृपाकटाक्ष सिद्ध्यर्थेन श्रीमन्तो महान्तो न गृह्णन्तु। सत्याः एताः आशिषः सन्तो सत्याः सन्तो यजमानस्य कामाः शोभनः शोभमानः कल्याणः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। यजमान्याः यजमानस्य दम्पत्योः यजमानस्य सहकुटुम्बानां राजद्वारे राजमुख्ये सर्वदा दिग्विजयप्राप्तिरस्तु। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। समस्तपापक्षेकरं बालाचामुण्डेश्वरी समेत अमरेश्वरस्वामी पादोदकं पावनं पिब। सालग्रामशिलापारि पापहारि विशेषतः आजन्मपापानां प्रायश्चित्तं दिने दिने నా జన్మదిన శుభాకాంక్షలు తెలియజేసిన మిత్రులందరికీ నా హృదయపూర్వక నమస్సులు. ఈ ప్రాంతం అంతా ఈ రాష్ట్రం అంతా సుభిక్షంగా బ్రహ్మాండంగా అవ్వాలని మనస్ఫూర్తిగా దేవుణ్ణి ప్రార్థిస్తున్నాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరింత సమాచారం కొరకు మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.